इदानीमहं बार्वी नदीतीरे अस्मि. बार्वी तीरे एव अत्र रामगिरि आश्रमः अस्ति. अत्र रामेश्वरम् इति सङ्कल्पः. अत्र एव सर्वेषां पितॄणां कृते अत्र श्राद्धकार्यं सर्व अत्र एव जनाः कुर्वन्ति. अत्र शिवमन्दिरमस्ति. तत्र लिङ्गपूजा भवति. तदनन्तरम् अत्र जनाः अस्थि निमज्जनम् अपि कुर्वन्ति. तेषां पूर्विकानां मरणं यदा समीपे अभवत् चेत् तत्र अस्थिपूजाम् अस्थिनिमज्जनम् अपि अत्र नद्यामेव ते कुर्वन्ति. आश्रमं तु 60 एकर् अत्र विस्तीर्णमस्ति आश्रमस्य. अत्र स्वामिना सह अहं सम्भाषणं कृतवान्. तस्य बहु किमपि अग्रे करणीयम् इति तस्य आग्रहः अस्ति, लक्ष्यमस्ति मनसि. पश्यतु कियत् सुन्दरतया अत्र जलं प्रवहति इति. ओम नमः शिवाय मन्त्रोच्चारणम् इदानीम् अत्र भवति. जनाः अस्थि निमज्जन कार्यम् इदानीं कुर्वन्तः सन्ति. ओम नमः शिवाय. ओम नमः शिवाय. केरळमध्ये चेङ्गोट्टुकोणम् इति स्थाने स्वामी सत्यानन्दसरस्वती अस्ति. सत्यानन्दसरस्वती स्वामिनः मुख्यशिक्षः मुख्यछात्रः अहं वदामि डिसैपल् इति रूपेण कृष्णानन्दसरस्वती स्वामी अस्ति. कृष्णानन्दस्वामी सरस्वती स्वामिना एव एतस्य आश्रमस्य स्थापनम् अभवत्. बदलापूर् इति स्थान रैल्यानतः समीपे अस्ति एतस्य स्थानं. किञ्चित् दूरे इति अहं वक्तुं शक्नोमि. बार्वी नदी जलं स्वीकृत्य गङ्गाजलमिति सङ्कल्पं कृत्वा पूर्णम् अत्र श्राद्धकार्यं भवन्ति. अत्र शिवमन्दिरमस्ति. भारतमातुः मन्दिरमपि अस्ति. अत्र गुरुपीठम् इति स्थानमस्ति. अत्र भारतमातुः, भारते तु बहु विरलमेव भारतमातुः मन्दिरम्. अत्र वैकुण्ठधाम इति अत्र लिखितमेव. अत्र भारतमातुः प्रतिमा अस्ति. भारतमातुः मन्दिरं पश्यतु. कियत् सङ्कल्पः, कियान् सङ्कल्पः स्वामिनः इति पश्यतु. अत्र भारतमातुः मन्दिरम्. इदानीम् अत्र अस्थि निमज्जनकार्यं भवति. स्वामी नेतृत्वेन एव सर्वमत्र कार्यं भवति. ओम नमः शिवाय. यस्य मरणम् अभवत् तस्य नो चेत् तस्याः सर्वे बन्धुजनाः आगत्य अस्थिनिमज्जनकार्यम् इदानीं कुर्वन्तः सन्ति. भोजनोदय
നമ്മളെ നോക്കി ചിരിച്ചുകൊണ്ട് നിൽക്കുന്ന ഹൃദയത്തെ മനസ്സുകൊണ്ട് ഞങ്ങളുടെ ഓം നമ ശിവായ കർപ്പൂരിലേക്കറ ഓം നമ ശിവായ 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 രാമഗിരി വൃഷഭരിगिरि इति स्वामिनः सङ्कल्पः अस्ति। अतः अत्र पम्बा इति अपि स्वामी अत्र सङ्कल्पं कृतवान्। उपरि शबरिमला इति स्थानं, मध्ये अळुदा एरुमेलिन मध्ये अळुदा, तदनन्तरं नीलिमला करिमला सर्वम् अत्र फलकानि स्वामिना स्थापितं। रामगिरि आश्रमतः कानिचन दृश्यानि इदानीं पम्बा नो चेत् रामेश्वरतः उपरि तत्र मन्दिरमस्ति, तत्र इदानीं गच्छन् अस्मि अहं। मार्गं पश्यतु, सर्वं केरळीयशैल्यामेव, निबिडवनमेव पश्यतु, तावत् सुन्दरमस्ति अत्र। स्वामिना सह अहं सहस्रमुखेषु संस्कृतम् इति विषये अपि भाषणं कृतवान्। स्वामिनः सहस्रमुखेषु संस्कृतकार्यार्थं बहु सन्देशमपि दत्तवान्। सः उक्तवान् एतस्य कार्यार्थं तस्य सर्वानुग्रहाः सन्ति एव इति सः उक्तवान्। आश्रमे गोशाला सन्ति, तदनन्तरं पूर्वमेव उक्तवान् अहं, निबिडवनमस्ति एव। पश्यतु, मुम्बैतः मम गृहतः प्रायशः 50 किलोमीटर् दूरे अस्ति आश्रमं। पश्यतु कियत् सुन्दरमस्ति इति। गोकुलं, गोशाला अत्र अस्ति। इदानीं तु गोचराः अटन्ति, विहरन्ति एव। अत्र तेषां कृते तु सम्पत् समृद्धिः एव, तेषां कृते सर्वम् अत्र लभ्यते एव, तृणं सर्वं लभ्यते। उपरि एव आश्रममस्ति, पश्यतु आश्रमस्य दृश्यम् इतः पश्यतु। अत्र मुख्यतया देवानां प्रतिष्ठा तु अस्ति एव। तदनन्तरं केरला मध्ये एळुत्तच्चन् इति एकः आसीत्, सः एव वाल्मीकि रामायणस्य मलयाळपरिभाषां किलिप्पाट्टिरूपेण कृतवान्। अतः एळुत्तच्चन् आचार्यस्य प्रतिमा अस्ति। तदनन्तरं बृहत् शिवप्रतिमा अस्ति। अग्रे विश्वस्य सर्वोत्तमः उन्नतः हनुमान् प्रतिमा अत्र स्थापनीयम् इति कृष्णानन्दमहाराजस्य आग्रहः अस्ति। अत्र सर्वेषाम् अत्र एळुत्तच्चन् प्रतिमा पश्यतु। तदनन्तरम् अत्र शिवप्रतिमा, सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति सङ्कल्पेन अत्र निर्मितं। पश्यतु, शिवः अस्ति, चट्टम्बिस्वामी अस्ति, नारायणगुरुः अस्ति, पृष्ठे आदिशङ्कराचार्यः अपि अस्ति, नन्दिभगवान् अस्ति, हनुमन्तः रूपमस्ति, शिवलिङ्गमस्ति, नन्देः लघुप्रतिमा अपि समीपे अस्ति। शिवलिङ्गस्य समीपे श्रीरामस्य नूतनप्रतिमा, तद् इदानीम् अयोध्यामध्ये यथा
तेन स्थापितं सर्वकारीयः तत्र देवस्थानेन यथा स्थापितं तादृशम् अत्रापि श्रीरामप्रतिमा आदिशङ्कराचार्य सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति सङ्कल्परीत्या एव स्वामी अत्र एतत् सर्वं कृतवान् एव. पश्यतु अत्र शनिमन्दिरमस्ति, शनीश्वराय मन्दिरमपि अस्ति. सर्वं स्वामिनः लक्ष्यं सर्वं सनातनधर्मप्रगतिः एव. पितृमण्डपमस्ति आश्रमे. तदनन्तरम् एतत्तु नूतनमेव, अहं पूर्वं न दृष्टवान्. सन्त एकनाथमहाराजस्य प्रतिमा अस्ति. महाराष्ट्रप्रदेशे अस्ति अस्माकम् आश्रमम्. अतः महाराष्ट्रे ये जननं कृतवन्तः साधूनां तेषामपि सम्यक् व्यवस्थां, तेषां सम्मानमपि अत्र स्वामी कृतवान् एव. सन्त एकनाथमहाराजस्य बृहत् विश्वरत्नपुरस्कारसम्मानित अत्र बृहत् हनुमन्तः प्रतिमा स्थापनीयम् इति स्वामिनः इदानीं लक्ष्यमस्ति. एतस्य कृते एव तस्य सर्वम् इदानीं प्रयासः च. पूर्वमहम् उक्तवान् एव, अत्र सर्वम् एरुमेली शबरिमलगमनमार्गं सर्वम् अत्र लिखितम्. एरुमेली, काळगेट्टि, अळुद, कल्लिडां कुन्न, शरंकुत्ति, करिमल, पंब इति तस्य. तदनन्तरम् अप्पाचिमेड्, नीलिमल इति सर्वं शबरिमला पम्बातः यानि स्थानानि सन्ति सर्वं स्वामी तत् अत्र कृतवान् एव. अत्र 5,000 लोकानां कृते अत्र उपवेष्टुं स्थानव्यवस्था अस्ति. स्वामी शिवानन्द सरस्वती मण्डपम् इति सः निर्माणं कृतवान्. अत्र रामरथम् अस्ति, यस्मिन् रथे स्वामी वर्षद्वयपूर्वं वा ततः अयोध्यातः रामेश्वरं प्रति मन्दिरनिर्माणपूर्वं तत्र गमनं कृतवान्, यात्रां कृतवान्, प्रयाणं कृतवान् मन्दिरनिर्माणाय. इदानीम् अत्र अयोध्यामन्दिरे मध्ये बृहत् राममन्दिरम् अस्ति एव. इदानीमहं स्वामी कृष्णानन्दगिरि महाराजस्य आश्रमे अस्मि. अत्र रामगिरि इति आश्रममस्ति. बदलापूर् स्टेशन्तः, रैल्यान स्टेशन्तः किञ्चित् दूरे अस्ति. एतस्य बहु सम्यक् स्थानमेव. अत्र स्वामिना सह अहं चर्चां कृतवान्. अस्माकं सहस्रमुखेषु संस्कृतम् इति कार्यक्रमस्य रूपरेखाम् अहम् उक्तवान्. अतः स्वामी इदानीम् एतस्य विषये किञ्चित् वदति. I am very glad to hear that you are teaching Sanskrit to different type of citizens of our country. When we accepted our name as Bharata, replacing India, it is a time for you to come up. Vivekananda told once that if Vedic culture, if you are able to raise each and every house, that day we can declare we are independent. So it's my request, spread this, and we are with you for making a Vasudhaiva Kudumbakam and a global leadership for the progress and prosperity of the world. Thank you. Jai Shri Ram.